गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान शृण्वन् नूतिभिः सेदसाधनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् यथं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्भातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठते सर्वं जगदिदं त्वयि लयमेष्यते सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरो गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तममनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपम् बिन्दुरुत्तररूपम् आधः सन्धानम् स्वगुम्भिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रथं च वरदं हस्तेर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुमोदितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादो प्रकृतेः पुरुषात् परम्
एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः स्वर्णाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत्सोमस्य सूर्यस्य सर्वलिङ्गग्रस्तावयति पाणिमन्त्रं पवित्रम् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्वमान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रत्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रवदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अहोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वगर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् माघाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्विकराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्नि प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् साईरामाय विद्महे आत्मारामाय धीमहि तन्नो बाबा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणं हरिं विश्ववेदं पुरुषत्तद्विश्वमजीवते हरिं विश्वस्यात्मेश्वरं शाश्वतं शममच्युतं
नारायणं महाग्नेयं विश्वात्मानं नारायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्याताध्यानं नारायणः परः यस्य किञ्चित् जगत्सर्वं दृश्यते श्रूयते वा अन्तर्वहित्य तद्धर्मं व्याप्य नारायणस्थितः अनन्तमव्यं कविगुं समध्रयन्तं विश्वशम्भुवम् पद्मघोषप्रतीघाजकं हृदयं चाप्युलोमुखम् अधोनिश्चापितस्यान्तेनाभ्यामुपरितिष्ठते कालमालाकुलं भाति विश्वस्यायतनं महते सन्ततुकं शिलाविस्तुलं भत्याघोषसन्निभम् तस्यान्ते सुशिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्थिर्विश्वतोमुखः ओग्रभगवन् दष्टन्नाहारमतिरकविः यर्योर्दमदस्यायैरस्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतनमस्तयः तस्य मध्ये वह्निशिखाणीयोर्ध्वा एरतो मध्यस्था विद्युल्लेखे भुवास्वरः एवारशोकवत्तन्वे वेदाभास्वत्तनोपमा अस्याशिखाया मध्ये परमात्मा व्यस्थितः ब्रह्म स शिव स हरिसेन्द्र श्रोक्षरः परमस्वराट् हृदयं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरोभाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् जातवेदसे सुनभामसो ममराति यतो निदहादिवेदः तनः परिषदति दुर्गाणि विश्वानावे वसुन्धुन्दरिताध्यग्निः आमग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलैर्जुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसरसे नमः अग्ने त्वं वारयार्भ्यो अस्मान् स्वस्तिभिर्दुर्गाणि विश्वा पूर्श्च पृथिवी बहुलानुर्वे भवातोकायतमयायल्यो विश्वाणिवा दुर्गः जातवेदसिन्धुन्नहामादुरितादिवर्षि अग्ने त्रिवन्मनसा गृणानोऽस्माकं बोध्यमिदाधुनुना रतनाजितगुं सहमानमुग्रमग्निगुं भुवे परमात्तदस्तात् तनः परिषदुर्गाणि विश्वासामद्देवोऽल्दुरिताध्यग्निः रत्नाशिनमीढ्योद्वरेषु धनाचहोधानव्यजगसि आञ्चाग्नेर्धर्मं विप्लय स्वास्मभ्यं ततो भगवाय तस्मात् ओभिर्जुष्टमहिजोर्युक्तं तवेन्द्रविष्णोर्णसञ्चरेम आगस्त्यरष्टमपि सम्मसानो वैष्णवीं लोकहिमादयन्ताम् आत्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् वेदा देवी दुषमाणा नाघात् विश्वासी भद्रा सुमनस्य माना अयाजुष्टानुतमाना दुरुक्तान् बृहत्पदेव विदते सुवीराः अयाजुष्टर्षर्भवति देभित्वया ब्रह्मा गतश्रेरुदत्वया अयाजुष्टश्चित्रं विन्दते वशुसानो दुषद्भद्रमिणो नमेदे महेन्द्रो ददातु मेधान् देवेदरस्पदे ऐधां मे अश्विना भुवावादत्तां पुष्करस्वजा अप्सरासु जया मेधा गन्धर्वेषु जन्मनः मेधातरस्पदे सामा मेधा सुरभिर्जुषतासु स्वाहा आमां मेधासुरभिर्विश्वरूपाहिरण्यवर्णा जगदीजगम्याम् ऊर्जस्वदेवयधा बिन्वमाना सामा मेधासु प्रतीकाजुषन्ताम् मयि मेधामयि प्रजामयि अग्निस्तेजो ददातु मयि मेधामयि प्रजां मयेन्द्र इन्द्रियं ददातु मयि मेधामयि प्रजां मयि सूर्यो व्राजो ददातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानसो हरेण नागं निहितं गुहायां व्यभ्राजदेन यदयो विशन्ति वेदान्तविज्ञानदुरच्चितार्था सन्न्यासयोगाध्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके सुमरान्तकाले परामृतात् परिमुच्यन्ति सर्वे अघ्रं विभावं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यदग्रस्तम् तत्रापि दघ्रं गगनं विशोकस्तस्मिन् यदन्तः तदुपासितव्यम्
यो वेदादौ स्वर प्रोक्तो वेदान्ते च प्रतिष्ठितः अस्य प्रकृतिलीनस्य परस्य महेश्वरः। ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यमोदोदैषवे नमः नमस्ते सुधन्वने बाहुभ्यामुदधे नमः या देशश्रमतमा शिवं बभूवधे तनुः शिवाशरव्यायातवदयानो रुद्रमृणय या ते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तनुभासन्तमया गिरिशन्ताभिजागसी आविशुं गिरिशन्तहस्ते विभर्चस्तवे शिवां गिरिधृतां कुर्माहिगुंसे पुरुषं जगत् शिवेन वचसाद्भागिरिशाच्छावदावसि यथा नः सर्वविद्यगदेक्ष्मघुं सुमनासत् अध्यवोचदद्वक्ता प्रथमोदीव्योऽभिषगे अहीगश्च सर्वाञ्जम्बयन् सर्वाच्चयादु धान्या अतो व्यस्ताम्रो अरुणोदमभ्रुस्तु मङ्गलः हे क्षेमागुं रुद्राभितो दिक्षु श्रुता सहस्रतो वैशागुं हेळहीमे अतो व्योमसर्पधिनीलग्रीभो विलोहितः उदयनं गोपादृशन्नदृशन्नधार्यः उदयनं विश्वभूतानि च दृष्टो मृळयादिनः नमोऽस्तु नीलग्रीवाय सहस्राच्छाय मीडुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्चनन्वरस्वम्भूयोराग्नियोर्जाम् यास्त्रते हस्तैषभः पराधा भगवो मम अवदत्यतनुस्मगुं सहस्राच्चलेषे मुगा शिवो नः सुमना भव विद्यन्तर्कवर्धिनो विशल्यो बाणवागुं मुत हरे सन्नस्येषमा पुरुषनिसङ्गति आदेहे निर्मे कृष्णमहस्ते बभूवते तनुः तयास्मान् विश्वदस्वमयक्ष्मया वरिभुजा नमस्ते अस्त्वायुधाय नाथताय धृष्टवे उमाभ्यामुदधे नमो बाहुभ्यां तव तन्वने हरिधे तन्वनो हेतिरस्मान् विनक्तु विश्वतः अथो ये तस्तभारे अस्मन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोमवे च नमः शङ्कराय च नमस्काराय च नमः शिवाय च शिवतराय च नमः तीर्याय च गोल्याय च नमः पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः कार्याय च लाभ्याय च नमः षष्ट्याय भेन्याय च नमः सिगत्याय च प्रवाह्याय च ॐ त्र्यम्बकं गजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं गजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् पञ्चमे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविडं च मे यन्ता च मे धर्ता च मे श्रेयश्च मे धृतिश्च मे विश्वं च मे महत्त्वमधं विश्च मे ज्ञात्रं च मे सूश्च मे मृदुश्च मे श्रीरं च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे रामयश्च मधीवादुश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे शुभं च मे शयनं च मे शूषा च मे सुधीरं च मे सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो हृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुषे वेदकं सर्वं यद्भूतं यच्च भव्यम् उतरामृतत्वस्येषानः यदन्नेनाधिरोहति एतावाणस्य महिमा अतोऽध्यायागश्च पूरुषः आदोऽस्य विश्वभूतानि
पादस्यामृतं दिवे त्रिपादूर्ध्वोदयेत् पुरुषः पादोऽस्येहाद्भवात् पुनः ततो विश्वं नक्षामद भाजनानहरे अभि तस्माद् विराड जायत विराजो अधिपुरुषः सजातो अत्यरिष्टः पश्चात् भूमिमधो पुरः यत् पुरुषेण हविषा देवा यज्ञमतन्वदः असन्तो अस्यासीधाध्यम् ग्रेष्मयत्मत्सरद्दविः सप्तास्यासन् परितयः त्रिसप्तः समिदकृताः देवायत्यज्ञन्तन्वानाः अभद्नन् पुरुषं दशुं तं यज्ञं बर्हिषि प्रौक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त आध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं बृहदाज्यम् अशोकस्ताकश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्माद्यज्ञात् सर्वहुतः वृषः सामानि जग्जुरे छन्दागुंसि जग्जुरे तस्मात् यजुस्तस्मात् जायत तस्मादश्वाजायन्त ये केचो भयाततः गावो जग्जुरे तस्मात् जाता जावयः यत्पुरुषं यदतुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु काहूरूपादावच्छयते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरुदस्य यद्वैश्यः अभ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत गादीन्द्रस्याग्निश्च प्राणाद्वायुरजायत आभ्यामासिदन्तरिक्षम् शेष्णोद्यौ समवर्तत अभ्यां भूमिर्दधस्तोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विमधनियरास्ते दाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रतिसहस्रदा त्वमेवं विद्वान् नमृतिः भवति अन्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः पाणिधर्माणि प्रथमान्यासन् देहरागं महिमानः सृजन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यस्सम्भूतप्रथव्यैरराक्ष विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधद्रूपमेधि तत्पुरुषस्य विश्वमाचारमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान् नमृतिः भवति अन्यः पन्था विद्यते यनाय प्रजापतिश्चर्तिगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य देहा परिजानन्ति योनिम् वरेर्जेनां पदमिच्छन्ति भेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः ऊर्ध्वो यो देवेभ्यो जातः नमोर्जाय ब्राह्मये वयं ब्राह्मं जनयन्तः देवाग्रे तद्ब्रुवन् यत्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वये ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणां तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीर्स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु पेषजं षण्णो अस्तु धिपदे संचतुष्पदे ॐ शान्तिः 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 यदक्षरपदभ्रष्टं मात्राहीनं तयद्भवेत् तत्सर्वं क्षम्यतां देवनारायणि नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्वसायीश्वरः अपराधसहस्राणि क्रियन्ते हर्निशं मयः दासो हि मामत्वा समस्वसायीश्वरः
नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वरः हरिः ओं दत्तश्री साईश्वरार्पणमस्तु श्री गुरुभ्यो नमः हरिः गजानना गजानना
शिव शंकर बोल साधु जय शिव शंकर बोल शिव शंकर बोल साधु जय शिव शंकर बोल शिव शंकर बोल साधु जय शिव शंकर बोल भोला बोल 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 साधु जय शिव शंकर बोल बोल साधु शिव शंकर
शंकर बोल साधु जय शिव शंकर बोल हे शेष शयना नारायणा हे शेष शयना नारायणा हे शेष शयना नारायणा हे शेष शयना पतये हर हर पार्वती पतये हर हर पार्वती पतये हर हर पार्वती पतये हर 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 शंकर महादेवा हर शंकर महादेवा हर शंकर महादेवा हर शंकर
గోవింద హే అనంత నంద గోపాల మోహన మురళీధర కామ గోపాల గోవింద హే అనంత నంద గోపాల నిత్య నిరంజన భక్తపరాయణ నారాయణ జగన్నాథన నిత్య నిరంజన భక్తపరాయణ నారాయణ జగన్నాథన నిత్య నిరంజన భక్తపరాయణ నారాయణ జగన్నాథన నిత్య నిరంజన భక్తపరాయణ గోవింద నారాయణ గోవింద గోవింద నారాయణ గోవింద గోవింద నారాయణ జగన్నాథన నిత్య నిరంజన భక్తపరాయణ నారాయణ జగన్నాథన నిత్య నిరంజన భక్తపరాయణ సనాతన నిత్య నిరంజన భక్తపరాయణ నారాయణ విభూషిత భవాని శంకర విభూషిత భవాని శంకర భయనాథన భోలా శివాయ శివాయ నమో ఓం నమః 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 శివాయ శివాయ నమో
ज्ञानमनन्तं ब्रह्म ज्ञानमनन्तं ब्रह्म ज्ञानमनन्तं ब्रह्म ज्ञानमनन्तं ब्रह्म
सीताराम हनुमंता राम सीता हनुमंता सीताराम हनुमंता राम सीता हनुमंता वानरवीरा हनुमंता वायुकुमारा हनुमंता अंजनीपुत्र हनुमंता बलवंता हनुमंता संजीवराय हनुमंता महानुभाव हनुमंता हनुमंता जय हनुमंता बलवंता हनुमंता हनुमंता जय हनुमंता बलवंता हनुमंता हनुमंता जय हनुमंता बलवंता हनुमंता शांति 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 समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु शांति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की जय।